गुणशीलस्य उपवासः। दृढवती त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा शाखायां लम्बमानं शवं स्कन्धे आरोप्य यथा पूर्वं मौनं श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, एतस्मिन् घोरे श्मशाने भीकरे मध्यरात्रे भवान् यत् एतत् कार्यं कुर्वन् अस्ति तस्य प्रतिफलं कीदृशं प्राप्येत इति अहं तु न जानामि। कदाचित् फलं कथमपि न सिद्ध्येत् एव, पुनः कदाचित् अनुहितरूपेण फलं प्राप्येत अपि। एतादृशस्य कारणं किम् इति महाबुद्धिनाम् अपि न जानाति। अत्र उदाहरणरूपेण गुणशीलनामकस्य कथां श्रावयामि। मार्गायासपरिहारार्थं तां कथां श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। रामनाथः अमृतपुरनिवासी। जनाः परस्परं वदन्ति स्म यत् रामनाथस्य गृहस्य पृष्ठतः स्थितायां वाटिकायां गुप्तनिधिः अस्ति इति। तस्य निधेः प्राप्त्यर्थं रामनाथः बहुधा प्रयत्नं कृतवान् आसीत्, किन्तु निधिः तेन न प्राप्तः आसीत्। कदाचित् कश्चन सन्यासी तस्य गृहम् आगतः। निधिविषये रामनाथेन पृष्टः सः उक्तवान्, सन्यासिनं सज्जनं वा भवान् दिनत्रयं यावत् गृहे भोजयतु। चतुर्थे दिने सः उपवासम् आचरतु। तदनन्तरदिने तस्य हस्ते कुद्दालं ददातु। सः यत्र खनति तत्र निधिः प्राप्यते इति। तदनन्तरदिने एव उत्तमानाम् अन्वेषणम् आरब्धवान् रामनाथः। यं सः उत्तमं भावयति स्म तं गृहं प्रति निमन्त्रयति स्म। एवम् आगताः रामनाथस्य गृहे वसन्तः ते दिनत्रयं समीचीनभोजनं प्राप्य चतुर्थे दिने उपवासव्रतम् आचरन्ति स्म। पञ्चमे दिने ते कुद्दालेन यदा खननं कुर्वन्ति स्म तदा निधिः तु न प्राप्यते स्म। अहम् उत्तमः न इति भावयन्तः ते खेदेन प्रतिगच्छन्ति स्म। केचन तु सन्यासी मिथ्यावचनम् उक्तवान् स्यात् इति वदन्ति स्म। दिनेषु गतेषु रामनाथस्य निमन्त्रणम् अङ्गीकुर्वन्तां संख्या न्यूना जाता। अथ कदाचित् सज्जनसत्कारं सूचितवान् सन्यासी एव पुनरपि रामनाथस्य गृहम् आगतवान्। तं रामनाथः प्रवृत्तं समग्रं निवेदितवान्। सर्वं श्रुत्वा सन्यासी गम्भीरस्वरेण, मया उक्तम् आसीत् यत् अतिथिद्वारा निर्जलोपवासः करणीयः इति। भवता निमन्त्रिताः अतिथयः तथा कृतवन्तः आसन् वा इति पृष्टवान्। रामनाथेन निमन्त्रिताः निर्जलोपवासं न कृतवन्तः आसन्। केचन क्षीरं पिबन्तः आसन्, पुनः केचन जलं पीतवन्तः आसन्। निर्जलोपवासः अतिथिभिः न अङ्गीक्रियेत इति चिन्तयित्वा रामनाथः सन्यासिनं पृष्टवान्, श्रीमन्, मया प्राप्यमाणनिधेः निमित्तम् अन्ये निर्जलोपवासं न कुर्युः इति भाति मम। अतः अहम् एव उपवासे प्रवृत्तः भावामि चेत् कथम् इति। स्वप्रयोजनार्थं निर्जलोपवासव्रतं यदि भवान् आचरेत् तर्हि तत् स्वार्थाय एव भवेत्, तेन न किमपि प्रयोजनम्। इतः अनतिदूरे लघुनगरम् अस्ति। तत्र गुणशीलः नाम कश्चित् अस्ति। तं गृहम् आनाय्य तस्य द्वारा निर्जलोपवासव्रतं कारयतु।
तेन भवतः इष्टं सेत्स्यति इति उक्त्वा सन्यासी ततः निर्गतवान्। अनन्तरदिने रामनाथः आदिनं प्रयाणं कृत्वा सायंकालसमये लघुनगरं प्राप्तवान्। गुणशीलस्य गृहं तु तेन विनायासं प्राप्तम्। तद्दृष्ट्वा रामनाथः आश्चर्यचकितः। सः चिन्तितवान् आसीत् यत् गुणशीलः निर्धनः स्यात् इति, किन्तु गुणशीलस्य गृहम् इन्द्रभवनायते स्म। महता वैभवेन युक्तं तत् दासदासीभिः पूर्णम् आसीत्। गुणशीलः तत्र महातेजसा विराजते स्म। आजानुबाहुः, सः उन्नतः दृढकायः च आसीत्। कौशेयवस्त्राणि बहूनि आभरणानि च धृतवान्। सः आलयस्य महाविष्णुः इव शोभते स्म। रामनाथं दृष्ट्वा आसनात् उत्थाय आगतः गुणशीलः महता आदरेण स्वागतीकृत्य आगमनकारणं पृष्टवान्। एतादृशं महाधनिकं मम अपेक्षां कथं वदेयम् इति चिन्तयन् रामनाथः मौनम् आश्रितवान्। तदा गुणशीलः एव आगमनकारणं निस्सङ्कोचं वदतु भवान् इति द्विवारम् अनुरोधपूर्वकम् उक्तवान्। अन्ते रामनाथः सङ्कोचम् अनुभवन् एव स्वस्य अपेक्षाम् उक्तवान्। गुणशीलः रामनाथस्य प्रार्थनां सहर्षम् अङ्गीकृतवान्। अद्य रात्रौ भवान् अत्रैव विश्रान्तिसुखम् अनुभवतु। श्वः प्रातः गच्छामः। तदभ्यन्तरे अहं सर्वसन्नाहं करिष्यामि इति उक्तवान्। एतत् श्रुत्वा रामनाथः नितरां सन्तुष्टः। गुणशीलस्य आतिथ्यस्य कारणतः सः रात्रौ सम्यक् निद्रां प्राप्तवान् अपि। अनन्तरदिने प्रातः गुणशीलस्य सेवकाः रामनाथम् उत्थाप्य स्नानं कारितवन्तः। तत्समये रामनाथः गुणशीलस्य स्वभावादिविषये तान् पृष्टवान्। तैः यत् उक्तं तत् रामनाथे आश्चर्यम् अजनयत्। गुणशीलः सेवकेभ्यः उत्तमवेतनं ददाति स्म, किन्तु कदाचित् विचित्रव्यवहारेण तान् खेदयति स्म। क्वचित् हसन्मुखतया वार्तालापं कृतवान् सः पुनः क्वचित् विनाकारणं तर्जयति स्म अपि। एवं तर्हि गुणशीलः सज्जनः उत दुर्जनः इति तान् पृष्टवान् रामनाथः। तस्मिन् सद्गुणाः यथा तथा दुर्गुणाः अपि सन्ति, किन्तु सः स्वदोषान् गोपयितुं प्रयत्नं न करोति इति तु तस्य वैशिष्ट्यम् इति उक्तवन्तः ते सेवकाः। एतत् श्रुत्वा रामनाथः आत्मनि उत्पन्नम् आतङ्कं निरोधम् अशक्नुवन् न जाने सः सन्यासी एतस्य सत्कारं कृत्वा एतस्य द्वारा उपवासः कारणीयः इति किमर्थम् उक्तवान् इति। एतस्य व्रताचरणात् मम प्रयोजनम् अस्ति वा न वा इत्यपि न ज्ञायते इति उक्तवान्। तदा सेवकाः एतस्य उपवासव्रताचरणवार्ता अस्माभिः अपि श्रुता एव। उपवासव्रताचरणार्थं भवता एषः कथं चितः इति वयं सर्वे आश्चर्यम् अनुभूतवन्तः। यतः अन्ये प्रतिदिनं त्रिवारम् आहारं सेवन्ते चेत् एषः तु दिने षड्वारं षड्रसोपोतं भोजनं करोति। एतादृशः अस्माकं स्वामी उपवासव्रतम् आचरितुं किं शक्नुयात् इत्येव आश्चर्यम् अस्माकम् इति उक्तवन्तः। एतत् श्रुत्वा रामनाथस्य आतङ्कः इतोपि प्रवृद्धः। तथापि सः सन्यासिनः वचने विश्वासं स्थापयन् मौनम् आश्रितवान्। ततः अल्पे एव काले प्रयाणार्थं शकटः सिद्धः। शकटे बहवः बान्धाः आसन्। रामनाथ गुणशीलाभ्यां सह कश्चन पाचकः अपि शकटे उपविष्टः आसीत्। गुणशीलः पाचकं प्रदर्शयन्, अहं भोजनप्रियः, एषः यं पाकं करोति
सः एव मह्यं विशेषतः रोचते। अतः एव अहं यत्र यत्र गच्छामि तत्र सर्वत्र मया सह एषः अपि भवति एव इति रामनाथम् उक्तवान्। ततः प्रयाणम् आरब्धम्। मध्ये प्रयाणं पाचकेन दत्तः उपहारः रामनाथगुणशीलाभ्यां खादितः। रामनाथः यावत् खादितवान् ततोऽपि द्विगुणितं खादितवान् गुणशीलः। पुनः अल्पे एव काले फलहारः सज्जीकृतः पाचकेन। रामनाथः एकं फलम् अपि खादितुं न शक्तवान् चेत् गुणशीलः तु विविधानि बहूनि फलानि आतृप्ति खादितवान्। किञ्चित् दूरं यदा गतं तदा तेन मार्गेण गच्छन् कश्चन पुरुषः गुणशीलेन दृष्टः। सः शकटं स्थगयित्वा तेन पुरुषेण सह वार्तालापं कृतवान्। मम पत्नी अस्वस्था अस्ति। चिकित्सार्थं वैद्येन सूचितानि मूलसस्यादीनि आनेतुं पार्श्वग्रामं गच्छन् अस्मि इति उक्तवान् सः पुरुषः। गुणशीलः तस्य गृहस्य परिस्थितिं ज्ञात्वा अनुकम्पवचनानि उक्तवान्। तदा सः प्रयाणिकः प्रार्थितवान्, श्रीमन्, मम पत्न्याः तीव्रम् अस्वस्थ्यम् अस्ति। यावत् शीघ्रम् औषधमूलानि अहं यदि गृहं नयेयं तर्हि मम पत्नी शीघ्रं स्वस्था भवेत्। अतः भवान् यदि शकटेन पार्श्वग्रामपर्यन्तं माम् अपि नयेत् तर्हि अहम् उपकृतः भवेयम् इति। तस्याः प्राणापायः तु नास्ति किल। अस्वास्थ्यं तु जीवने सहजम्, प्राप्तम् अनुभोक्तव्यम् एव। 5 वर्षेभ्यः पूर्वं नवनीतं चोरितवान् स्यात् इति शङ्कया भवतः पत्नी मम पुत्रं सम्यक् ताडितवती आसीत्। तस्य फलम् अनुभवन्ती अस्ति सा। अनुभवतु नाम इति तम् उक्त्वा तस्मै शकटे स्थलम् अदत्त्वा शकटचालकम् उक्तवान्, शकटम् अग्रे नयतु इति। गुणशीलस्य व्यवहारं दृष्ट्वा रामनाथः आश्चर्यचकितः। पुनः किञ्चित् दूरं यदा गतं तदा मार्गस्य पार्श्वे रुदन् उपविष्टः कश्चन दृष्टः। गुणशीलः शकटं स्थगयित्वा शकटात् अवतीर्य तं पश्यन्, भवान् नरसिंहः खलु? किमर्थं रुदन् उपविष्टवान् भवान् इति पृष्टवान्। नरसिंहः रुदन् एव, मम पिता देवराजः 4 दिनेभ्यः पूर्वं दिवङ्गतः। इदानीं पितृवियोगं सोढुम् अशक्नुवन् किं कर्तव्यता विमूढः सन् अत्र उपविष्टः अस्मि इति उक्तवान्। किं देवराजः दिवङ्गतः? हा हन्त, सर्वं दैवाधीनं। यदा अहं बालः आसम् तदा सः वाटिकास्थम् आम्रफलम् आनीय मह्यं ददाति स्म इति वदन् गुणशीलः अपि अश्रूणि स्रावितवान्। तदा नरसिंहः एव आत्मानं निगृह्य गुणशीलं सान्त्वनवचनानि उक्तवान्। किन्तु अत्रान्तरे गुणशीलः उच्चैः हसन्, भवतः पिता दुष्टः आसीत्। यावज्जीवनं सः वञ्चनाम् एव करोति स्म। कर्मकरान् वञ्चनया पीडयति स्म। मदीयम् अल्पां भूमिं वञ्चनया स्वायत्तीकृतवान् आसीत् सः। अतः सः दुष्टः अमृतः यत् तत् मम सन्तोषाय एव इति उक्त्वा शकटम् आरुह्य ततः प्रस्थितवान्। नरसिंहस्य पिता वञ्चकः एव स्यात् नाम, तथापि एवं निष्ठुरतया कथनं तु न उचितम् इति रामनाथः अचिन्तयत्। प्रयाणम् अग्रे अनुवृत्तम्। मध्याह्नसमये गुणशीलः शकटं स्थगयित्वा सम्यक् भोजनं कृतवान्। रामनाथः किञ्चिदेव भोजनं कर्तुं शक्तवान्। अत्रैव किञ्चित् विश्रान्तिम् अनुभवाम, पुनः भोजनं समाप्य एव प्रयाणम् अनुवर्तयाम इति उक्तवान् गुणशीलः। हा हन्त,
कीदृशी बुभुक्षा एतस्य इति स्वगतम् उक्तवान् रामनाथः। विश्रान्तेः अनन्तरं गुणशीलस्य भोजनं प्रवृत्तम्। ततः प्रस्थितौ तौ सायंकालसमये रामनाथस्य गृहं प्राप्तवन्तौ। रामनाथगृहे गुणशीलस्य व्यवहारः विचित्रः आसीत्। आदौ सः रामनाथपत्न्याः सौन्दर्यं सद्गृहिणीत्वं च प्रशंसितवान्। पुनः अल्पे एव काले एषा गृहस्य शुचिताविषये सर्वथा अनवधानवती इति निन्दितवान्। रामनाथस्य पुत्रान् दृष्ट्वा सुन्दराः बालाः एते इति प्रशंसितवान् सः क्षणकालानन्तरे सर्वथा दुश्चेष्टापराः बालाः एते इति निन्दितवान्। रामनाथ, भवतः निधिनिमित्तम् अहं सहायकः अभवम् यत् तत्तु महते सन्तोषाय इति उक्तवान् गुणशीलः। किञ्चित् कालानन्तरं भवतः निमित्तं मया सकलवैभोगं परित्यज्य आगत्य कष्टम् अनुभोक्तव्यम् अभवत् अत्र इति कोपेन उक्तवान्। एवम् एव प्रथमं दिनम् अतीतम्। पुनः दिनद्वयं यावत् रामनाथ गृहे सन्तोषेण एव तिष्ठन् आतृप्ति भोजनं कृतवान् गुणशीलः। तृतीयदिने रात्रौ गुणशीलः रामनाथस्य पत्नीम् उक्तवान्, श्वः मम जलसेवनम् अपि नास्ति, तादृशः कठिनोपवासः, पाककरणक्लेशः नास्ति भवत्याः इति। चतुर्थे दिने उपवासः, किन्तु गुणशीलः पाचकद्वारा भक्ष्याणि कारयित्वा त्रिवारं भोजनं कृतवान्। उपवासदिने एवं भोजनं करोति खलु भवान् इति यदा रामनाथः उक्तवान्, तदा गुणशीलः, षड्वारं भोजनकरणं मम नित्यप्रवृत्तिः। अद्य तु मया त्रिवारम् एव भोजनं कृतम्। मम एतत् कृत्यं निर्जलोपवासायते एव इति उक्तवान्। यः निधिः प्राप्यते तत्र पादभागः मह्यं दातव्यः भवता इत्यपि उक्तवान् सः। एतत् सर्वं दृष्टवतः रामनाथस्य आतङ्कः प्रवृद्धः। अनन्तरदिने यदा गुणशीलः खनित्रेण खननं कृतवान्, तदा ठन् इति शब्दः श्रुतः। पुनः कश्चित् खननं यदा कृतं, तदा सुवर्णनाणकैः पूर्णः कलशः प्राप्तः। वेतालः एवं कथां समाप्य अवदत्, अये राजन्, गुणशीलः निर्जलोपवासं न कृतवान् चेदपि रामनाथः निधिं कथं प्राप्तवान्? गुणशीले उत्तमपुरुषलक्षणानि तु न दृश्यन्ते। मरणावस्थाम् आपन्नायाः पत्न्याः विषये अनुकम्पायां प्रदर्शनीयां कोपं प्रदर्शितवान् सः। मृतपितृकस्य नरसिंहस्य पुरतः निष्ठुरवचनानि उक्तवान्। यः निधिः प्राप्यते तत्र चतुर्थ्यांशः दातव्यः इति वदन् प्रतिफलापेक्षाम् अपि प्रकटितवान्। एतस्य सर्वस्य परिशीलनात् ज्ञायते खलु निधिप्राप्तिः काकतालीयन्यायेन अभवत् इति, न तु व्रतादीनां प्रभावः इति। किं गुणशीले सद्गुणाः सन्ति इति वयं वक्तुं शक्नुयाम? किं सन्न्यासिनः वचनं मिथ्या आसीत्? एतेषां सन्देहानां समाधानं जानन् अपि यदि भवान् न वदेत्, तर्हि भवतः शिरः सहस्रदा भग्नं भवेत् इति। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः उक्तवान्, जगति केवलसद्गुणवान् कोऽपि न भवति। यः उत्तमः भवति सः यदि स्वस्य दुर्गुणान् गोपयति, तर्हि तस्य प्रगतिः कुण्ठिता भवति। गुणशीलः तु सद्गुणान् दुर्गुणेभ्यः पृथक् कृतवान् आसीत्। अतः एव तस्य सद्गुणाः दुर्गुणाः चापि सर्वैः ज्ञायन्ते स्म। तस्मिन् द्विविधं व्यक्तित्वम् आसीत्। अतः एव सः दिने षड्वारं भोजनं करोति स्म।
सज्जनत्वकारणतः सः अन्येषाम् उपकारं करोति स्म। दुर्जनत्वकारणतः अन्यान् द्विषन् स्वार्थगुणं प्रदर्शयति स्म। सज्जनत्वकारणतः सः रामनाथस्य साहाय्यं कर्तुम् इष्टवान्। रामनाथस्य पत्न्या कृतं भोजनं कृतवान् च। दुर्गुणत्वकारणतः सः पाचकद्वारा पाकं कारयित्वा भोजनं कृतवान्। उपवासदिने दुर्जनव्यक्तित्वेन भोजनं कृतम् आसीत्, किन्तु सज्जनव्यक्तित्वेन निर्जलोपवासः एव कृतः आसीत्। सः तस्मिन् द्विवारम् एव भोजनं कृतवान्, न तु षड्वारम् इत्येतत् एव अत्र प्रमाणम्। एतस्मात् एव निधिः प्राप्तः। निधिप्राप्तिः काकतालीया तु सर्वथा न इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः अदृश्यः भूत्वा वृक्षस्य शाखाम् अवलम्बितवान्।